नमस्कार। वसंत पंचमी के पावन पर्व के शुभ उपलक्ष्य में आप सबके लिए लेकर आए हैं एक ऐसा स्तोत्र जो अंधकार रूपी अज्ञान को मिटाकर ज्ञान रूपी श्रेष्ठ विद्या और बुद्धि प्रदान करने वाला है। यह स्तोत्र माता सरस्वती के द्वादश अर्थात 12 नामों के स्मरण का एक दिव्य स्तोत्र है। इस स्तोत्र का नाम श्री सरस्वती द्वादश नाम स्तोत्रम है। इस दिव्य स्तोत्र को जो मनुष्य प्रातःकाल, मध्याह्न काल एवं सायकाल को पढ़ता है, वह सर्वसिद्धि सहित माता सरस्वती की कृपा दृष्टि प्राप्त करता है एवं उस व्यक्ति के जिह्वा के अग्रभाग में सरस्वती जी का निवास होता है। तो आइए प्रेम पूर्वक इस दिव्य स्तोत्र का श्रवण करें। श्री सरस्वती द्वादश नाम स्तोत्रम्। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाह समायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पंचमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं मम ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादश नामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाह समायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पंचमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं मम ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादश नामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाह समायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पंचमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं मम ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादश नामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाह समायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पंचमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं मम ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादश नामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाह समायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पंचमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं मम ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं मम ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं मम ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूप सरस्वती। सरस्वती त्वयं दृष्ट्या वीणा पुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नामा द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्तामष्टमं ब्रह्मचारिणी। नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी। ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी। सा मे वसुतु जिह्वाग्रे ब्रह्मरूप सरस्वती।